शब्दानां लौकिकानां वेदानां च नित्यत्वम् अङ्गीक्रियते चेदपि एकः प्रजापतिः सम्प्रदायप्रवर्तकः इत्यत्र किं प्रमाणम् इति प्रश्नः कृतः। इदानीं प्रकारान्तरं वदति। एकः प्रजापतिः सम्प्रदायप्रवर्तकः मास्तु। एकः प्रजापतिः सम्प्रदायप्रवर्तकः मास्तु, बहवः सम्प्रदायप्रवर्तकाः भवन्तु। 88,000 सम्प्रदायप्रवर्तकाः इति वाक्यं वर्तते। 88,000। तत्र 88,000 नाम 88 उत्तर सहस्रमिति नार्थः। 88,000 नाम सहस्रसङ्ख्यायाः तथा गुणनं कर्तव्यम्। 88,000 ऋषीणां सम्प्रदाय 88,000 ऋषयः सम्प्रदायप्रवर्तकाः इति एकं वचनम् अस्ति। तेन वचनेन किं ज्ञायते? इदं सर्वं तु कथम् इति तु वक्तुं न शक्यते। 88,000 सम्प्रदाय ऋषयः सम्प्रदायप्रवर्तकाः इति इदं तु इदानीन्तनकाले अस्माभिः विश्वसितुं कदाचित् न शक्येत। 88,000 तत्र ऋषयः सम्प्रदायप्रवर्तकाः कथं भवन्ति इति तु प्रश्नः भवति। परन्तु तथा भवति ग्रन्थेषु। बहूनां ऋषीणां बहवः ऋषयः सृष्ट्यन्तर अधीतं वेदं ते ऋषयः स्मरन्ति सुप्तप्रतिबुद्धन्यायेन इति। सुप्तप्रतिबुद्धन्यायेन कथम्? एकः कल्पः गतः, प्रलयो जातः, पुनः सृष्टिः जाता, तदानीं तमेव वेदं एते स्मरन्ति सुप्तप्रतिबुद्धन्यायेन इति। उदयनाचार्यैः इदमेव उक्तमस्ति, प्रतिपन्निशीथनिद्राणाम् इति। प्रतिपदि अध्यापकाः निद्रां कुर्वन्ति इति मन्यताम्। अनन्तरं द्वितीयायां पुनः वेदम् अध्यापयन्ति। पूर्वं यः वेदः उक्तः स एव वेदः किल इदानीं स्मृत्वा पाठ्यते। तद्वत् सुप्तप्रतिबुद्धन्यायेन सम्प्रदायप्रवर्तकत्वं स्वीक्रियते। बहवः प्रवर्तकाः ऋषयः। एकः प्रजापतिः प्रवर्तकः इत्युक्तौ भवतः रूपतिर्भवति। बहवः ऋषयः प्रवर्तकाः भवन्तु। एवञ्च कृतकाशङ्का वेदः कृतकः इति आशङ्का तावत् निवर्तिता चेत् वेदस्य नित्यत्वं समर्थितं। तथापि अनुपादानं जगन्निर्माणम् अशक्यम् अभ्युपगन्तुं सम्प्रदायप्रवर्तकाः भवता उक्ताः। वेदस्य नित्यत्वम् उक्तं, परन्तु उपादानं किमिति भवता वक्तुं न शक्यते। उपादानं नाम समवायिकारणम्। अनुपादानं जगन्निर्माणं भवता उपपादयितुं न शक्यते। अनुपादानं जगन्निर्माणम् अशक्यम् अभ्युपगन्तुम् इति। औपनिषदास्तु नाम प्रकृत्यादीनां जगत्कारणत्वं तु उपादानत्वं तु निरस्तम्। औपनिषदाः सृष्टिप्रलयवादाः, उपनिषत्सु सृष्टिप्रलयवादाः सन्ति, पुराणेषु सृष्टिप्रलयवादाः सन्ति। एते सर्वेपि कथं नेतव्याः? अर्थवादतया नेतव्याः इति। औपनिषदाः सृष्टिप्रलयवादाः, पौराणिकाश्च सृष्टिप्रलयवादाः, पुराणे वर्तमानाः सृष्टिप्रलयवादाश्च अर्थवादतया नेतव्या। अर्थवादः तत्र किमपि भवतु चैवं, तथापि नास्माकं काचित् क्षतिः न पुराणेषु सृष्टिप्रलयवादाः, उपनिषत्सु सृष्टिप्रलयवादाः प्रामाणिकाः इत्येव मन्यताम्। अस्माकं का क्षतिः? सम्बन्धनित्यत्वं स्वीकर्तव्यं, वेदप्रामाण्यं च स्वीकर्तव्यम्। उभयत्र अनुपत्तिः कापि नास्ति इति वदति। इतः परं वैशेषिकमतम् उच्यते। वैशेषिकास्तु पौरुषेयत्वमेव शब्दार्थसम्बन्धानां वेदानां च अङ्गीकुर्वन्तः अनुमानेन सृष्टिप्रलयौ ईश्वरञ्च शिशाधैषन्तः प्रयोगम् आरचयन्ति
तत्र औपनिषदाः सृष्टिप्रलय उपपादयन्ति इत्युक्ते वैशेषिकाः शब्दः अर्थः सम्बन्धः एते त्रयः अपि पौरुषेयाः इति वदन्ति। एते त्रयः अपि पौरुषेयाः इति वदन्ति। अनुमानेन सृष्टिप्रलयौ साधयितुम् इच्छन्ति, ईश्वरञ्च अनुमानेन साधयन्ति। तेषाम् अयं प्रयोगः। लोके त्रिविधं वस्तु जातं संप्रतिपन्न चेतन कर्तृकं घटपटादिकं। घटपटादिकं संप्रतिपन्न चेतन कर्तृकं। संप्रतिपन्न चेतन कर्तृकत्व अभाववत् आकाशादिकं चेतन कर्तृकं न इत्यत्र सर्वेषां संप्रतिपत्तिः वर्तते। घटपटादिकं चेतन कर्तृकम् इत्यत्र सर्वेषां संप्रतिपत्तिः वर्तते। परन्तु तृतीयम् एकमस्ति। किमस्ति? महीधर दूर्वाङ्कुरादि। तत् संप्रतिपन्न चेतन कर्तृकं न। संप्रतिपन्न चेतन कर्तृकत्व अभाववत् अपि न। आकाशादिषु चेतन कर्तृकत्वं नास्ति इति निश्चितं। घटपटादिषु चेतन कर्तृकत्वम् अस्ति इति निश्चितम्। एतद् भिन्नं महीधर दूर्वाङ्कुरादि वर्तते। तत्र तद्विषये इदानीं विचारः क्रियते। क्षित्यादिकं बुद्धिमत् कर्तृकं कार्यत्वात् घटादिवत् इति। क्षित्यादिकं बुद्धिमत् कर्तृकं कार्यत्वात् घटादिवत् इति अनुमानम् अत्र उच्यते। बुद्धिमत् कर्तृकं नाम बुद्धि इति उपलक्षणम्। इच्छावत् कर्तृकम् इत्यपि वक्तुं शक्यते। अस्तु, क्षित्यादिकं कार्यम् इति कथं ज्ञायते? हेतुसिद्धिः अस्ति वा? कार्यत्वात् बुद्धिमत् कर्तृकत्वं साध्यते इत्युक्तं। कार्यत्वात् बुद्धिमत् कर्तृकत्वं साध्यते इत्युक्तम्। अत्र प्रश्नः, क्षित्यादिकं कार्यं सावयवत्वात् घटादिवत् इति समाहितः। नाम क्षित्यादीनां कार्यत्वम् अस्ति चेत् किल बुद्धिमत् कर्तृकत्वं साधयितुं शक्यते। कार्यत्वं साधनीयं, सावयवत्वात् साध्यते इति। तत्र किं पुनः पृथिव्यादेः समवायिकारणं पार्थिव आप्य तैजस वायवीय परमाणुजातं यथा स्वं पृथिव्यप्तेजो वायूनां समवायिकारणं। तत्र पश्यतु, सावयवत्वम् इत्यस्ति किल। किं नाम सावयवत्वम् इति प्रश्नः। सावयवत्वं नाम सोपादानकत्वम् इति उच्यते। अस्माकं भाष्येपि अयं विचारः वर्तते। भाष्ये व्याख्यानादिषु किं नाम सावयवत्वम्? अवयवसमवेतत्वं वा? अवयवसमवेतत्वं सावयवत्वम् इति सामान्यतः वक्तव्यं किल नैयायिकभाषया। तत्र सोपादानकत्वम् इति निश्चयः कृतः। अत्र बहुषु स्थलेषु भाष्यस्य पूर्वोदाहरणं वर्तते। अस्माकं भाष्यस्य, श्रीभाष्यस्य मया तु तदा स्मर्यते, उच्यते। मम स्मरणमेव न्यूनमस्ति। मम तत्र कदाचित् तच्चिन्तापि न भवति, कदाचिदेव चिन्ता भवति। तथा चिन्ता भवति चेदपि तत्र बहूनि स्थलानि लभ्यन्ते। तत्र सावयवत्वम् इत्युक्तं किल। पृथिव्यादीनां सावयवत्वं कथम् इति चेत् समवायिकारणवत्वं। पृथिव्यादीनां समवायिकारणं किं? पृथिव्याः समवायिकारणं पृथिवी परमाणुः, आप्य परमाणुः जलस्य समवायिकारणं। तत्र इदं पश्यतु, परमाणुषु पृथिवी परमाणुः, जल परमाणुः, तेजः परमाणुः इति भेदः वर्तते। पार्थिव आप्य तैजस वायवीय परमाणु जातं यथा स्वं पृथिवी आपु तेजो वायूनां समवायिकारणं। न हि प्रलये परमाणूनां प्रलयः अस्माकमस्ति सांख्यादिवत्। सांख्यमते सर्वं प्रलीनं भवति, प्रकृतिमात्रं भवति। अस्माकं मते परमाणूनां प्रलयकाले नाशः नास्ति। कार्यद्रव्याणि तु द्यणुकादीनि सर्वाण्येव ईश्वरेच्छया विश्लिष्ट अवयवानि प्रलीयन्ते। कार्यद्रव्याणि द्यणुकमारभ्य सर्वाणि भवन्ति। कार्यद्रव्याणि द्यणुकमारभ्य भवन्ति। तानि सर्वाण्यपि द्रव्याणि ईश्वरेच्छया
विश्लिष्ट अवयवानि प्रलीयन्ते विश्लिष्ट अवयवानि प्रलीयन्ते अवयवानां विश्लेषः भवति तर्हि विश्लेषः भवति चेत् सर्वं प्रलीयन्ते सर्वं प्रलीयते परमाणवस्तु मिथः असंयुक्ताः तिष्ठन्ति जणुकमस्ति जणुक अवयवयोः विश्लेषः भवति तर्हि जणुकं नष्टम् इत्यर्थः परमाणवस्तु मिथः असंयुक्ताः तिष्ठन्ति व्योमादयश्च क्षेत्रज्ञाश्च आत्मीय धर्माधर्मयुक्ता एव अवतिष्ठन्ते व्योमादयः अवतिष्ठन्ते क्षेत्रज्ञाः आत्मानः अपि अवतिष्ठन्ते परन्तु धर्माधर्मयुक्ताः अवतिष्ठन्ते पुनः सृष्टिः अपेक्षिता किल सृष्टौ तु धर्माधर्मयोः अपेक्षा अस्ति अतः क्षेत्रज्ञाश्च आत्मीय धर्माधर्मयुक्ता एव अवतिष्ठन्ते सर्गकाले पुनः ईश्वरेच्छां क्षेत्रज्ञ अदृष्टञ्च निमित्तम् आसाद्य परमाणुषु कर्माणि उत्पद्यन्ते सृष्टिकाले ईश्वरेच्छा भवति ईश्वरेच्छा क्षेत्रज्ञस्य अदृष्टम् इदम् उभयमपि निमित्तं भवति इदं निमित्तं भवति निमित्तम् आसाद्य परमाणुषु कर्माणि उत्पद्यन्ते ईश्वरे तत्र ईश्वरेच्छा तो अपेक्षिता परन्तु धर्माधर्मौ अपि अपेक्षितौ धर्माधर्म अनुरोधेन ईश्वरः तावत् किं भवति सुसृक्षति तस्य सुसृक्षा भवति इयं सुसृक्षा धर्माधर्म अनुसारेण भवति तदानीं परमाणुषु क्रिया जायते तद्वशाच्च मिथः संयुक्ताः चतुष्टयेऽपि परमाणवः चतुष्टये इति बहुवचनं चतुष्टयेऽपि परमाणवः चतुष्टयेऽपि बहुवचनं कथं भवति चतुष्टयेऽपि परमाणवः इत्यस्ति चतुष्टये इति तु एवं चतुष्टये इति बहुवचनप्रयोगः चत्वारः इत्यर्थे चतुष्टये चतुःशब्दः तय प्रत्ययः चतुष्टयम् इति भवति ब्राह्मणानां चतुष्टयम् इति प्रयोगः परन्तु चतुष्टये इति प्रयोगः वर्तते तत्र अयं बहुवचनप्रयोगः वैयाकरणात् प्रष्टव्यः चतुष्टयेऽपि परमाणवः पृथ्वी परमाणवः जलपरमाणवः तेजः परमाणवः वायुपरमाणवः जणुकादिक्रमेण यथा स्वं पृथिव्यादिकं भूतचतुष्टयम् आरभन्ते जणुकादिक्रमेण मया पूर्वमेव उक्तमिति मन्ये मया पूर्वम् उक्तमिदं तत्र जणुकादिक्रमेण सृष्टिः भवति उभये इति भवति खलु आचार्य उभये भवति चतुष्टये इति भवति एवं किल तय प्रत्ययान्तः इति कृत्वा सर्वनामसंज्ञकत्वात् सर्वे इति वदतु जसः शी भवति तद्भवति जसषि भवति अनिल तो वैयाकरणः इति मया विस्मर्यते तदा तदा समीचीनं चतुष्टयेऽपि परमाणवः जणुकादिक्रमेण यथा स्वं पृथिव्यादिकं भूतचतुष्टयम् आरभन्ते निमित्तभूत क्षेत्रज्ञ अदृष्टवैचित्र्याच्च निमित्तभूत क्षेत्रज्ञ अदृष्टवैचित्र्याच्च जरायुज अंडज उद्भिज स्वेदज भिन्नं शरीर भेदम जरायुजम अस्पदादि विषये अंडजम पक्षी विषये उद्भिजम स्थावर विषये स्वेदजम कृम्यादि विषये एतादृश भिन्नं शरीर भेदम ईश्वरेच्छा कारित संयोग विशेषवशात् परमाणवः आरभन्ते ईश्वरेच्छया कारितः यः संयोग विशेषः तद्वशात् परमाणवः शरीर विशेषम् आरभन्ते इति वैशेषिकाणां प्रक्रिया न तु एतदपि युक्तम् इदमपि असमीचीनं न हि इच्छामात्रेण प्रयत्नमन्तरेण परमाणुषु स्पन्दोत्पत्तिः सम्भवति इच्छामात्रेण परमाणुषु स्पन्दः क्रिया कथं सम्भवति इच्छा कारित प्रयत्नवशेन शरीर स्पन्दोत्पत्तिः अद्यत्वेपि दृश्यते लोके पश्यन्तु इच्छामात्रेण कार्यं भवति वा इदानीं
अहं किञ्चित् स्पन्दे अहं स्पन्दे तदर्थं मम प्रयत्नः अपेक्षितः केवलम् इच्छा मात्रम् अस्ति चेत् न भवति इदं तु स्पष्टं तदेव वदति इच्छाकारितप्रयत्नवशेन शरीरस्पन्दोत्पत्तिः अद्यत्वेऽपि दृश्यते इदानीमपि दृश्यते इत्यस्य कोऽर्थः इति चेत् इदानीमपि दृश्यते तर्हि परमाणुषु स्पन्दोत्पत्तिः इच्छा मात्रेण कथं भवति एकं वाक्यं वदन्ति इच्छा मात्रं प्रभो सृष्टिः इति सः इच्छति एवं वा इच्छा मात्रं प्रभो सृष्टिः इति अस्माकं तत्र ग्रन्थकाराः अपि लिखन्ति इच्छा मात्रं प्रभो सृष्टिः इति श्रुतिवाक्यं खलु आचार्य श्रुतिवाक्यं वा भवतु इदं तु प्राचीनं गौडपादकारिका इति अस्माकं भाषणे एवं वा परन्तु इदं तु प्राचीनं प्रामाणिकं वाक्यम् इच्छा मात्रं प्रभो सृष्टिः इति परन्तु अयं पृच्छति इच्छा मात्रेण सृष्टिर्भवति वा प्रयत्नः अपेक्षितः इति ईश्वरोऽपि प्रयतत इति चेत् ईश्वरेऽपि प्रयत्नः अस्तु न अशरीरस्य प्रयत्नः सम्भवात् अशरीरस्य ईश्वरस्य प्रयत्नः कथं सम्भवति सर्वगता हि आत्मानः शरीरप्रदेशे एव प्रयत्नम् आरभन्ते न बहिः इदानीं वैशेषिकमतं किं भवति आत्मानः विभवः सूत्रमस्ति वैशेषिकसूत्रं विभवान् महान् आकाशस्तथा चात्मा इति सूत्रं विभवात् इति प्रयुक्तं वैभवम् इति प्रयोक्तव्यं विभवात् महान् आत्मा महान् नाम विभुः इत्यर्थः महान् आकाशः विभवान् महान् आकाशः तथा च आत्मा आकाशः यथा विभुः तथा आत्मा भी विभुः इति वैशेषिकसूत्रं तर्हि सर्वगता हि आत्मानः शरीरप्रदेशे एव प्रयत्नम् आरभन्ते शरीरप्रदेशे एव प्रयत्नम् आरभन्ते न बहिः प्रयत्नं नारभन्ते अतः शरीरापेक्षः प्रयत्नः अस्माकं प्रयत्नः सर्वोऽपि शरीरम् अपेक्षते ईश्वरस्य शरीरं भवान् न स्वीकरोति प्रलयकाले च सर्वकार्याणां प्रलयात् ईश्वरशरीरमपि प्रलीनमिति कथम् अशरीरः प्रयतेत अयमेव वदति ईश्वरस्य शरीरं नास्ति इति वैशेषिकः यद्यपि वदति अयमेव वदति प्रलयकाले सर्वमपि प्रलीनं शरीरमपि नास्ति ईश्वरस्य शरीरमेव न भवति किल प्रलयकाले किल प्रयत्नः वक्तव्यः सृष्टेः प्राक् तदानीम् ईश्वरस्य प्रयत्नः कथं भवितुमर्हति शरीरमेव नास्ति किल तदानीम् इति न च अशरीरस्य इच्छापि सम्भवति मुक्तात्मनाम् इव अशरीरस्य इच्छापि न सम्भवति मुक्तात्मनाम् इव मुक्तात्मनाम् इच्छा भवति वा नैयायिकमते मुक्तात्मानः के पाषाणकल्पाः तेषां सुखमपि नास्ति दुःखमपि नास्ति पाषाणकल्पः मोक्षः इति वदन्ति अत्र एकं श्लोकम् अहं विस्मृतवान् गौतमः तत् ऋषिः प्रवर्तकः तस्य पत्नी अहल्या पाषाणकल्पा आसीत् अतः सः पाषाणकल्पः मोक्षः इति चिन्तितवान् पाषाणकल्पा सा आसीत् किल सा मोक्षावस्थायाम् आसीत् इति चिन्तितवान् इति कश्चन परिहासः वर्तते तत्र कालिदासेनापि उक्तं रामपाद रजसाम् अनुग्रहः इति श्लोकः वर्तते रामपाद रजसाम् अनुग्रहः 11 सर्गे तत्र अयं गौतमः एतादृश मोक्षं स्वीकरोति इति तत्र लिखितमस्ति विस्मृतवान् अस्तु तत्र मुक्तात्मनां शरीरं नास्ति इच्छापि नास्ति तेषां किमपि नास्ति किल मुक्तात्मनां ज्ञानमेव नास्ति चेत् इच्छा कथं भवति तद्वत् अशरीरस्य भगवतः इच्छापि नास्ति इति नापि ज्ञानं सम्भवति प्रयत्नो नास्ति इत्युक्तं भगवतः इच्छापि नास्ति इत्युक्तं नापि ज्ञानं सम्भवति इन्द्रियादेरभावात् इन्द्रियादिकं नास्ति चेत् ज्ञानं कथं
नित्यमस्त्य ज्ञानं नित्या च इच्छा नित्यश्च प्रयत्न इति चेत् तत्र नित्येच्छा नित्यज्ञानं नित्येच्छा नित्यप्रयत्नः इति खलु नैयायिकाः वदन्ति। तत्र वदति ज्ञानम् इच्छा प्रयत्नः एते सर्वेपि ज्ञानम् इच्छा प्रयत्नः ज्ञानम् इच्छा प्रयत्नः इति त्रयाणामपि अनित्यत्वं भवति। यत्र यत्र ज्ञानत्वं तत्र तत्र अनित्यत्वं, यत्र यत्र इच्छात्वं तत्र तत्र अनित्यत्वं, यत्र यत्र प्रयत्नत्वं तत्र तत्र अनित्यत्वम् इति व्याप्तिः अस्ति। तर्हि ईश्वरेऽपि एते ज्ञानेच्छा प्रयत्नाः सन्ति चेत् ते अनित्या एव स्युः, नित्याः न भवेयुः। अनित्याश्चेत् शरीरम् अपेक्षितं, शरीरावच्छेदेन किल एते जायन्ते, शरीरप्रदेशे जायन्ते। शक्यते हि प्रयोक्तुं क्षित्यादिकं न अशरीरि चेतनकर्तृकं प्रतिबन्धिः क्षित्यादिकं न अशरीरि चेतनकर्तृकम्। अशरीरि चेतनकर्तृकत्वं किल त्वया साध्यते, क्षित्यादिकं न अशरीरि चेतनकर्तृकं न नित्यप्रयत्न नित्येच्छा नित्यज्ञान कर्तृकं। बहुव्रीहि समासः। नित्यप्रयत्नः नित्यः प्रयत्नः यस्य सः नित्यः अथवा नित्यः चासौ प्रयत्नश्च नित्यप्रयत्नः, नित्या च असौ इच्छा च नित्येच्छा, नित्यञ्च तत् ज्ञानञ्च नित्यज्ञानं, नित्यप्रयत्नः नित्येच्छा नित्य ज्ञानानि च यस्य सः नित्यप्रयत्न नित्येच्छा नित्यज्ञानः तादृश नित्यज्ञानश्चासौ कर्ता च इति वा बहुव्रीहिसमासः भवति। किमर्थमिति चेत् एकैकत्र बहुव्रीहिसमासः क्रियते चेत् नित्येच्छः इति भविष्यति, नित्येच्छा इति न भविष्यति। अतः सर्वं कृत्वा अनन्तरं बहुव्रीहिसमासः क्रियते। तर्हि प्रतिपद्याये नित्यशब्दस्य को लाभः चेत् भवतु किल। नित्यज्ञानं नित्यश्चासौ नित्यञ्च ज्ञान च नित्यश्चासौ प्रयत्नश्च नित्यप्रयत्नः। नित्य लाभः मास्तु, लाभः समासः एवं भवति। नित्या चासौ इच्छा च नित्येच्छा, नित्यञ्च तत् ज्ञानञ्च नित्यज्ञानं, नित्यप्रयत्नः नित्येच्छा नित्यज्ञानञ्च यस्य सः कार्यत्वात् घटवत्। घटः अशरीरि चेतनकर्तृकः न शरीरि चेतनकर्तृकः एव भवति। घटवत् ननु घटस्यापि ईश्वरकर्तृकत्वम् अस्त्येवेति साध्यहीनो दृष्टान्तः। घटस्यापि ईश्वरकर्तृकत्वम् अस्त्येव, अतः दृष्टान्तः साध्यहीनः। किम् उच्यते इति चेत् घटः केन क्रियते? कुलालेन क्रियते, परन्तु कुलालः यथा कर्ता तथा ईश्वरोऽपि कर्ता। कुलालः यथा कर्ता तथा ईश्वरोऽपि कर्ता। अवगतं वा? कुलालः यथा कर्ता तथा ईश्वरोऽपि कर्ता। तर्हि अशरीरि चेतनकर्तृकत्वं न इति भवता उक्तं किल। अशरीरि चेतनकर्तृकत्वम् अस्ति किल, न इति कथं वक्तुं शक्यते? ईश्वरस्य कर्तृ नमः कुलालेभ्यश्च कर्मारेभ्यश्च ओ नमः। श्रुतिरे वदति, मया नोच्यते इदम्, उदयनाचार्येण उक्तं। श्रुतिरे वदति नमः कुलालेभ्यश्च कर्मारेभ्यश्च इति। तत्र प्रश्नः कृतः व्याख्याने, कुलालेभ्यश्च इति बहुवचनमस्ति। भगवान् कुलालश्चेत् कुलालाय इति किल भवेत्। तत्र बहुत्वं वेदे तु न विवक्षितं, वैदिकं वचः किल इति। एवञ्च ईश्वरस्यापि कर्तृत्वमस्ति, ईश्वरः अशरीरि। तर्हि अशरीरि कर्तृकत्वं नास्ति इति कथं वक्तुं शक्यते? साध्यहीनत्वं दृष्टान्ते घटे। अत्र अन्यदपि उदयनाचार्यैः पृच्छते, कुलालः कर्ता भवति चेत् ईश्वरः कथं कर्ता भवति अत्र इति चेत् संभेदे नान्यतरवैयर्थ्यम् इति न्यायः स्वीकृतः। संभेदे न अन्यतरवैयर्थ्यम्। संभेदो नाम मेलनं। मेलने अन्यतरस्य वैयर्थ्यं तु नास्ति,
अन्यतरस्य वैयर्थ्यं तु नास्ति किल। यथा पञ्चगव्यमस्ति किल, पञ्चगव्यप्राशनं क्रियते, पञ्चगव्ये तु प्राधान्येन कस्य प्राशनं क्रियते, ज्ञायते वा? गोमूत्रस्य एव तत्र प्राधान्यं, परन्तु सर्वमपि तत्र गोमयं भवति, क्षीरं भवति, दधि भवति, घृतं भवति, सर्वमस्ति किल चेत् सम्भेदे नान्यतर वैयर्थ्यम् अधिकं भवति चेत् वैयर्थ्यं किमपि नास्ति। अतः कुलालोऽपि कर्ता ईश्वरोऽपि कर्ता इत्युक्तवान्। तदेव अत्र वदति साध्यहीनो दृष्टान्तः अशरीरिकर्तृकत्व अभावो नास्ति इति। तथापि कुलालस्यापि कर्तृत्वात् न ईश्वरकर्तृकत्वं घटस्य। कुलालोऽपि कर्ता किल, तर्हि केवल ईश्वरकर्तृकत्वं तु घटस्य नास्ति, केवल ईश्वरकर्तृकत्वं घटस्य नास्ति। स च कुलालः शरीरी भवति इति, परन्तु अशरीरिकर्तृकत्व अभावः कथं वक्तुं शक्यते? शरीरिकर्तृकत्वमपि वर्तते, अशरीरिकर्तृकत्वमपि वर्तते इति किल वक्तव्यं चेत् तर्हि एवं प्रयोगः कर्तव्यः। क्षित्यादिकं न केवल अशरीरी आत्मादिकर्तृकं, क्षित्यादिकं न केवल अशरीरी आत्मादिकर्तृकं कार्यत्वात् घटवत्, कार्यक्षित्यादिकं न केवल अशरीरी आत्मादिकर्तृकं कार्यत्वात् घटवत् वस्तुत्वात् व्योमादिवत् इति। इदानीम् अवगम्यते वा? केवल अशरीरी आत्मकर्तृकं न, अत्र अशरीरिकर्तृकत्वम् अस्तु घटे, अशरीरी आत्मकर्तृकत्वं घटे दृष्टान्ते भवतु, केवल अशरीरी आत्मकर्तृकत्वम् अस्ति वा? कुलालः अपि तत्र कर्ता वर्तते। एवं दृष्टान्तेन क्षित्यादिषु महीधरादिषु किं ज्ञातम्? ईश्वरकर्तृकत्वं गतं, केवल अशरीरिकर्तृकत्व अभावः साधितः, केवल अशरीरिकर्तृकत्व अभावः साधितः। अवगतं वा? साक्षादेव प्रतिसाधनं कर्तव्यम् इति। प्रतिसाधनं नाम सत्प्रतिपक्षः इति। तदुपरि अथ ईश्वर शरीरं नित्यम् अंगीकृत्य मध्ये एकम् अनुमानम् अस्ति वस्तुत्वाद् व्योमवत। तदनन्तरं एवं हेतुदृष्टान्तौ सर्वथा निर्दोषौ, हेतुरपि निर्दोषः दृष्टान्तोऽपि हेतुरपि निर्दोषः दृष्टान्तोऽपि निर्दोषः घटोऽपि निर्दोषः इति। तथा क्षित्यादिकं न बुद्धिमत् कर्तृकम्। अत्र आत्मादिकर्तृकम् इति अस्ति किल पूर्वस्मिन् अनुमाने। आत्मादि इति आदिपदं किमर्थम्? आत्मादि इति आदिपदं किमर्थम् इति चेत् तत्र द्वितीय अनुमानम् अस्ति किल, नित्यप्रयत्न नित्येच्छा नित्यज्ञानकर्तृकं न भवति। नित्यप्रयत्न नित्येच्छा नित्यज्ञानकर्तृकं न भवति इति द्वितीय अनुमानम् अस्ति किल, तदनुमानं मनसि निधाय आदिपदं प्रयुक्तम्। आत्मादिकर्तृकम् आदिपदेन नित्यप्रयत्न नित्येच्छा नित्यज्ञानं स्वीक्रियते इति। इतः परं पुनः अत्र उच्यते क्षित्यादिकं न बुद्धिमत् कर्तृकं शरीरिकर्तृकत्व विरहात् व्योमवत् इत्यनुमानम्। क्षित्यादिकं न बुद्धिमत् कर्तृकं शरीरिकर्तृकत्व विरहात् व्योमवत् इत्यनुमानम्। व्योमवत् इति अनुमानं तदपि अनुमानम् अत्र उच्यते। बुद्धिमत् कर्तृकत्वं साध्यते, बुद्धिमत् कर्तृकत्व अभावः प्रतिहेतुना साध्यते, अतएव प्रतिपक्षानुमानम् इत्युच्यते। प्रतिपक्षानुमानं नाम केनचित् हेतुना पक्षे साध्यं साध्यते चेत् अन्येन हेतुना साध्याभावः साध्यते, बुद्धिमत् कर्तृकत्वाभावः साध्यते इति। इतः परं सः पृच्छति ईश्वर शरीरमपि नित्यं भवतु, प्रलयेपि सशरीरम् ईश्वरं स्वीकुर्यात् इति चेत् तथा सति सावयवत्वम् ईश्वर शरीरे अनैकान्तिकं भवति।
पश्यतु सावयवत्वात् सावयवत्वम् ईश्वर शरीरे अनैकान्तिकं न क्षित्यादेः कार्यत्वं साधयेत् क्षित्यादिकं कार्यं सावयवत्वात् इत्युक्तं सावयवत्वम् ईश्वर शरीरे अस्ति तत्र कार्यत्वं नास्ति नित्यमिति भवता एव उच्यते नित्यमिति भवता उच्यते ज्ञायते वा अपि च सशरीरकर्तृकत्वं दूर्वाङ्कुरादीनाम् अनुपपन्नम् अंकुरः वर्तते अंकुरः सशरीरकर्तृकः इति भवता कथं वक्तुं शक्यते अनुपलब्धि बाधितमिदं ह्यः बीजं स्थापितम् उक्तं बीजं ह्यः उक्तम् अद्य अंकुरो जातः इति मन्यताम् अंकुरः सशरीरेण पुरुषेण कृतः इति केनापि दृष्टं वा न दृष्टं सशरीरकर्तृकत्वं च दूर्वाङ्कुरादीनाम् अनुपपन्नम् अनुपलब्धि विरोधात् तेन किम् उच्यते सशरीरकर्तृकत्वं अत्र ईश्वरः साधनीयः ईश्वरस्यापि शरीरं नित्यं स्वीकर्तव्यम् इति पूर्वपक्षः समाधानं किम् उक्तं सावयवत्वम् ईश्वर शरीरे अस्ति तत्र कार्यत्वं नास्ति नित्यत्वं किल स्वीकृतं कार्यत्वं नास्ति अतः व्यभिचारदोषः इति एकं समाधानं द्वितीयं समाधानं किमस्ति सशरीरकर्तृकत्वं त्वया साध्यते ईश्वरानुमाने अशरीरकर्तृकत्वमेव साधितं नैयायिकेन ईश्वरस्य शरीरमपि अस्तु इति उच्यते चेत् इच्छा प्रयत्नादिः शरीरं विना कथं भवति इति पृष्टे अस्तु शरीरमपि ईश्वरस्य अस्तु इति चेत् तर्हि वदति तर्हि दृष्टान्ते पक्षे एव बाधा भवति दूर्वाङ्कुरादिषु सशरीरकर्तृकत्वं प्रत्यक्षबाधितम् इति वा वदतु अनुपलब्धिबाधितम् इति वा वदतु अनुपलब्धि प्रमाणम् एतैः अधिकतया स्वीकृतं नैयायिकैः प्रत्यक्षम् इत्युच्यते प्रत्यक्षबाधितम् अत्र एकैकस्य विषये महान् विचारः वर्तते प्राचीन न्यायग्रन्थेषु नवीन न्यायग्रन्थेषु वेदान्तदेशिक ग्रन्थे न्यायसिद्धाञ्जने महान् विचारः वर्तते व्याख्याने रत्नपेटिका नाम्नि व्याख्याने अद्भुत विचारः कृतः वर्तते नवीन नैयायिकरीत्या परिष्कारः कृतः वर्तते अस्माभिः चिन्तयितुमेव न शक्यते तथा तैः चिन्त्यते नवीन परिष्काररीत्या तत्र वाचस्पतिमिश्रैः आरब्धमस्ति तात्पर्यटीकायां ततः परं बहुभिः तत्र पराक्रमः कृतः ईश्वरानुमानविषये एकं प्रकरणमेव वर्तते तत्त्वचिन्तामणौ एकं प्रकरणमेव वर्तते परन्तु अयं ग्रन्थकारः प्राचीनग्रन्थान् सर्वानपि आलोच्य अत्यन्तं सूक्ष्मतया ताः पङ्क्तिः अत्र योजयति सर्वं लिखितुम् इदानीमेव अस्माकं तर्कपादः गच्छत्येव कदा समाप्यते इति न ज्ञायते सर्वं लिखति चेत् कदा गच्छति कदा समाप्यते अस्तु सशरीरकर्तृकत्वं मया स्वीक्रियते इति चेत् तद् अनुपलब्धिबाधितमस्ति पक्षे एव दूर्वाङ्कुरादिषु तद् नास्ति बाधा भवति किञ्च प्रतिकार्यं प्रयत्नभेदेन भवितव्यं नाम एकैककार्यं प्रति प्रयत्नः भिन्नः एव भवति अन्यो हि पादसञ्चरणे प्रयत्नः अन्यश्च बाहु उद्धरणे तत्र पादसञ्चरणे एकः प्रयत्नः बाहु उद्धरणे अपरः प्रयत्नः यदि ईश्वरे प्रयत्नः नित्यः स्यात् स च प्रयत्नः एकः इति कृत्वा विचित्रकार्याणि न भवेयुः कार्यवैचित्र्यं प्रति प्रयत्नवैचित्र्यं कारणम् इति ईश्वरे तु एक एव प्रयत्नः भवता स्वीकृतः नित्यः इति तथा व्यर्थ एव असौ प्रयत्नः व्यर्थः भवति यदि तु अनन्तकार्यानुरूपाः अनन्ता एव प्रयत्नाः सर्वदैव ईश्वरे अवतिष्ठेरन् अनन्तकार्य अनुरूपाः अनन्ता एव प्रयत्नाः सर्वदैव ईश्वरे यदि अवतिष्ठेरन् तथा सति प्रलयकारणीभूतस्य परमाणु विश्लेषकस्य प्रयत्नस्य सर्गकालेऽपि अवस्थानात् प्रलयकारणीभूतस्य परमाणु विश्लेषकस्य प्रयत्नस्य प्रलयकारणीभूतः परमाणु विश्लेषकः प्रयत्नः
सृष्टिकाले अस्ति वा न वा तत्र बहवः प्रयत्नाः अनन्ताः प्रयत्नाः सर्वेपि नित्याः इत्युक्तौ सृष्टिहेतुभूतप्रयत्नः यदा अस्ति तदानीं प्रलयहेतुभूतप्रयत्नोऽपि अस्ति किल एव अस्ति किल उभावपि प्रयत्नौ नित्यौ संयोजकस्य तत्र सर्गहेतुः प्रयत्नः संयोजकप्रयत्नः परमाणुद्वय संयोगहेतुभूतप्रयत्नः परमाणुद्वय संयोगहेतुभूतप्रयत्नः सृष्टिहेतुः प्रयत्नः सः प्रलयकालेऽप्यस्ति नाम सृष्टिकाले प्रलयहेतुभूतप्रयत्नः अस्ति प्रलयकाले सृष्टिहेतुभूतप्रयत्नः अस्ति उभयोः परस्परविघातात् न सृष्टिः स्यात् परस्परविघातः भवति इति सृष्टिः न स्यात् प्रलयोऽपि न स्यात् सृष्टिरपि न स्यात् प्रलयोऽपि न स्यात् यच्च क्षेत्रज्ञ अदृष्टवैचित्र्यात् कार्यवैचित्र्यं न प्रयत्नः समानः भवतु क्षेत्रज्ञस्य अदृष्टवैचित्र्यात् कार्यवैचित्र्यं भवति इत्युक्तौ तदपि न युक्तं न हि दृष्टकारणवैलक्षण्यम् अन्तरेण अदृष्टवैलक्षण्यमात्रात् कार्यवैलक्षण्यं सिद्ध्यति अद्भुतप्रश्नः अयं वेदान्तिभिरपि तत्र अनुसर्तव्योऽयं प्रश्नः समाधातव्यः अयं दृष्टकारणवैलक्षण्यं नास्ति चेत् अदृष्टवैलक्षण्यमात्रात् कार्यवैलक्षण्यं न भवति उदयनाचार्यैः उक्तं तस्य एतावन्मात्रार्थत्वादिति अत्र दृष्टं सर्वमपि अस्ति दृष्टकारणं सर्वमपि अस्ति तदानीम् अदृष्टं नास्ति इति कृत्वा विलम्बः न कार्यविलम्बः न भवति अवगम्यते वा मया सम्यक् पठितं स्वामी मया सम्यक् अधीतम् अदृष्टं नास्ति मम अंकाः नागच्छन्ति इति कश्चित् वदति चेत् किं कुर्मः तथा नास्ति अदृष्टं तु किं करोति दृष्टकारणानि सर्वाण्यपि एकत्रीकरोति तदेव अदृष्टस्य कार्यं सामग्री संघटनं करोति अदृष्टम् अतः अदृष्टविलम्बेन विलम्बः नास्ति अदृष्टविलम्बेन विलम्बः नास्ति इति उदयनाचार्यैः उक्तं तच्छायया एव अयं वदति दृष्टकारणेषु वैलक्षण्यं नास्ति चेत् अदृष्टवैलक्षण्येन कार्यवैलक्षण्यं कथं भवति तदेव वदति न हि अदृष्टशतेनापि ताळबीजम् अन्तरेण ताळवृक्षः निष्पद्यते विनापि बीजम् ईश्वरमहिम्ना सर्वं सिद्ध्यति इति चेत् तर्हि बीजं मास्तु ईश्वरमहिम्ना सर्वं भवति इत्युक्तौ न तत्रैव प्रमाणाभावात् ईश्वरे एव प्रमाणाभावात् इत्युक्तम् नित्यत्वे हि वेदानाम् अवसिते वेदाः नित्याः इति ज्ञातं तत्प्रामाण्यबलेन ईश्वरस्य अपरिच्छेद्यः महिमा नित्य वेदाः नित्याः इति ज्ञातं वेदानां प्रामाण्यं तु निश्चितं अतः ईश्वरस्य अपरिच्छेद्यः महिमा स्वीक्रियते वेदः वदति ईश्वरस्य महिमा अपरिच्छेद्यः इति सृष्टिप्रलयौ ऋतुलिङ्गन्यायमाश्रित्य सिद्ध्येयुर्नव अयम् अत्यन्तं जागरूकः जातः किमर्थम् ईश्वरनिन्दा कर्तव्या इति कृत्वा वेदाः नित्याः इति ज्ञातं वेदानां प्रामाण्यं च ज्ञातं वेदे तावत् ईश्वरस्य अपरिमितः महिमा उक्तः वर्तते सृष्टिप्रलयौ उक्तौ ऋतुलिङ्गन्यायेन ऋतुलिङ्गन्यायः पूर्वमेव मया उक्तः ऋतुलिङ्गन्यायेन सृष्टिप्रलयौ उक्तौ एतत् सर्वं सिद्ध्यति वा न वा सिद्ध्यति इति वा स्वीकरोतु न सिद्ध्यति इति वा भवतु वेदांस्तु अनादृत्य वेदान् अनादृत्य इदानीं समाधानम् अयं वदति पश्यतु केवल अदृष्टवशेन व्यवस्था न भवति इत्युक्तं किल तर्हि वेदः वदति चेत् स्वीक्रियते इदमेव वेदान्तिनां मतं वेदांस्तु अनादृत्य दृष्टानुसारेण पर्वते इव अनुमानम् अत्यन्त अलौकिकेऽर्थे प्रवर्तयताम् उपेक्षैव उत्तरम् इति उपरम्यते तत्र वेदान् अनादृत्य पर्वते धूमेन यथा वन्यनुमानं क्रियते तद्वत् अत्यन्त अलौकिकः भगवान् अनुमानेन साध्यते इति यः प्रवर्तयति तेषाम् उपेक्षा कर्तव्या इति उपरम्यते तस्मात् न सर्गादिकालेपि सम्बन्धकारणम् अतः सर्गादिकालेपि सम्बन्धः क्रियते
संबंधः अनित्यः सर्गादिकाले क्रियते मायावत् समयादयः इति समयः नाम संबंधः संकेतः अस्य पदस्य अयमर्थः इति समयः तत्र सृष्टिकाले क्रियते इति उदयनाचार्यादिभिः उक्तं तेषाम् अयम् आशयः मायावी किं करोति मायावी स्वहस्ते एकं सूत्रं गृहीत्वा शिलापुत्रकं दूरे स्थापयति दूरे स्थापितेन शिलापुत्रकेण साकं सूत्रं योजयति तत् सूत्रम् अन्येन न दृश्यते आगच्छ इति वदति एवं तत्र अङ्गुल्यादिना सूत्रं किञ्चित् चालयति शिलापुत्रकः आगच्छति गच्छति आगच्छ इत्युक्तौ आगच्छति गच्छ इत्युक्तौ गच्छति तद्दृष्ट्वा अन्येषां ओ आगच्छ इत्युक्तौ आगमनम् अर्थः आगच्छ इत्युक्ते आगमनं प्रतीयते गच्छ इत्युक्ते गमनं प्रतीयते इति व्युत्पत्तिः जायते किल तद्वत् भगवान् मायाविवत् सृष्टिकाले अन्यः जीवः नास्ति किल सृष्टिकाले प्रथमतः जाताः जीवाः सर्वेपि किमपि न जानन्ति तेषां घटशब्दस्य घटः अर्थः पटशब्दस्य पटः अर्थः इति कथं बोधनीयम् इति चेत् तत्र मायावत् समयादयः अस्माकं सिद्धान्ते एवं स्वीक्रियते बदरिकाश्रमे भगवान् अष्टाक्षर उपदेशं कृतवान् इति स्वीक्रियते कस्मै कृतवान् नरनारायणरूपेण अयं नरः भगवतः एव अंशः भगवान् एव नरनारायणरूपेण स्थित्वा शिष्याचार्यरूपं स्वीकृतवान् इति उच्यते परन्तु इदानीं बदरिकाश्रमं प्रति मया गतं तत्र अष्टाक्षरस्य कोऽपि सम्बन्धः एव न दृश्यते तत्र द्वादशाक्षरमेव सर्वदा वदन्ति वासुदेव द्वादशाक्षरमस्ति किल तदेव सर्वदा पठन्ति तत्र अष्टाक्षरस्य पाठः तत्र न दृश्यते अपेक्षितं चेत् अस्माभिः गत्वा पठित्वा आगन्तव्यं तावदेव तत्र तु न पठन्ति अस्तु तद्वत् संकेतः समयः कृतः इति नैयायिकानां रीतिः परन्तु एते वदन्ति तथा किमपि नास्ति वेदाः नित्याः सम्बन्धः नित्यः अर्थो नित्यः सर्वेपि अन्ये शब्दाः नित्याः तर्हि कुत्र सम्बन्धस्य करणं सम्बन्धकरणार्थम् ईश्वरः नापेक्षितः पदात् प्रत्ययतः श्रुतेः इति श्लोके इदमेव उक्तमस्ति कार्यायोजनधृत्यादेः पदात् प्रत्ययतः श्रुतेः वाक्यात् संख्या विशेषाच्च साध्यो विश्वविद अव्ययः इति श्लोके पदात् इत्यत्र इदमपि उक्तमस्ति नाम भगवान् तत्र संकेतेन ज्ञायते पदानां संकेतकर्ता कश्चित् भवति किल सः संकेतकर्ता अस्मदादिः न भवति इति कृत्वा भगवान् सिद्ध्यति इति इतः परम् अशक्यञ्च कर्तुं सर्वशब्दानां सम्बन्धकरणं सर्वेषां शब्दानां सम्बन्धकरणम् अशक्यम् इति वदति तत्र महाभाष्ये उच्यते किल सर्वाणि पदानि इंद्राय बृहस्पतिः उक्तवान् वक्तुम् आरब्धवान् नान्तं जगाम तत्र किमपि न एकैकं पदं वदति एक वोकाबुलरी इति वदन्ति किल तद् एकैकं पदं वदति चेत् नान्तं जगाम इन्द्रः अध्येता बृहस्पतिश्च प्रवक्ता इति उच्यते एवमेव सर्वेषां शब्दानां सम्बन्धकरणम् अशक्यम् इति अत्र उच्यते अस्तु श्वः पश्यामः।